सरस सरल मनोज्ञ मंगल देव भाषा संस्कृतम् मधुर भाषा संस्कृतम् मृदुल भाषा संस्कृतम् मृदुल मधुर मनोहरामृततुल्य भाषा संस्कृतम् देव भाषा संस्कृतम् वेद भाषा संस्कृतम् भेदभाव विनाशकं खलु दिव्य भाषा संस्कृतम् अमृत भाषा संस्कृतम् अतुल भाषा संस्कृतम् सुकृति जनहृति परिलसित शुभवरद भाषा संस्कृतम् भुवन भाषा संस्कृतम् भवन भाषा संस्कृतम् भरत भुवि परिलसित काव्य मनोज्ञ भाषा संस्कृतम् शस्त्र भाषा संस्कृतम् शास्त्र भाषा संस्कृतम् शस्त्र शास्त्र मृदर्श भारत राष्ट्र भाषा संस्कृतम् सरल भाषा संस्कृतम् अस्माकं विद्यालयः नवनिर्मितस्य संस्कृतकक्षस्य सरस भाषा संस्कृतम् सरस सरल मनोज्ञ मंगल देव भाषा संस्कृतम् मधुर भाषा संस्कृतम् मृदुल भाषा संस्कृतम् मृदुल मधुर मनोहरामृततुल्य भाषा संस्कृतस्य अध्यापनार्थं विविधाः शैक्षणिक साधनानि क्रीडाङ्गणानि च निर्मिता संस्कृतम् देव भाषा संस्कृतम् वेद भाषा संस्कृतम् भेदभाव विनाशकं खलु दिव्य भाषा संस्कृतम् संस्कृत भाषा तथा भारतीय संस्कृत संबंधितानि अनेकानि पुस्तकानि सन्ति इतानि पुस्तकानि अस्माकं ज्ञानं च प्रददति संस्कृत पुस्तको છે જેમ કે સંસ્કૃત ચિત્રો સુભાષિતો અનેક પુસ્તકો છે नमस्ते मम नाम जगन्नाथ अस्मिन् वर्षे संस्कृतभाषायाः सुन्दराः वेदाः प्रतिष्ठापिताः सन्ति वेदं एस्ट्रोनॉमी केमिस्ट्री અને મેથોડોલોજી જેવા સંસ્કૃતમાં લખેલા છે વારસો છે આપણો વારસો છે મહાભારત રામાયણ પુરાણ સાહિત્ય કાવ્ય સાહિત્ય શાસ્ત્ર સાહિત્ય આ બધું સંસ્કૃતમાં લખેલું છે नमस्ते मम नाम मानवी अस्ति अत्र अतिथिना नामानि संस्कृत दर्शका संस्कृतम् अतुल भाषा संस्कृतम् सुकृति जनहृति परिलसित शुभवरद भाषा संस्कृतम् भुवन भाषा संस्कृतम् भवन भाषा संस्कृतम् भरत भुवि परिलसित काव्य